आप्यायस्व समे तु ते विश्वतः समहृष्णियम् भवाचस्य सङ्गते क्षीरेण स्नपयामि अकारिषञ्जिष्णाश्वस्य वाजिनः सुरभिन आयोगुम् दध्वा स्मर्मि शुक्रमसि ज्योतिरसिते जोषि देवो वः सविदौत्पुना त्वच्छिद्रेण पवित्रेण रसो सूर्यस्याश्मिः आज्येन स्मर्पयामि मधुवदृतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्दोषधीः मधुनः कमृतोशसि मधुमत्पार्थिवगुं रजः मधुव्यौरस्तु नः पिता मधुना न अस्तु सूर्यः मार्थीर्गावो भवन्तु नः मधुना स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवे तु नाम्ने स्वादुर्नित्राय वरुणाय भयवे बृहस्पतये मधुमाङ्गलाभ्यः शर्करया स्म प्रयामि याः फलिनेर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिः प्रचोदास्तानो मुञ्चन्त्वगुंहसः फलोदकेन